गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् श्रीविघ्नेश्वराय नमः सोमो वायेतस्य राज्यमादत्ते यो राजा सन्द्राज्यो वा सोमेन यजते देवसु वामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुं सवाः त एवास्मै सवान् प्रयच्छन्ति त एनं पुनः सुवन्ते राज्याय देवसु राजा भवति बहुक्वै बह्वश्वायै बहुवजाविकायै बहुरीह्यवायै बहुमाशतिलायै बहुहिरण्यायै बहुहस्तिकायै बहुदासपूरुषायै रयमत्यै पुष्टिमत्यै बहुरायस्पोषायै राजा अस्तु ॐ राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेन आप्नोति सर्वं जयति ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ दिगम्बराय विद्महे अवधूताय धीमहि तन्नो दत्त प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् ॐ यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेर प्रचोदयात् ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस महेश्वरः ॐ शान्तिः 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 श्रीदत्ताञ्जनेय परिवार देवताभ्यः नमः वेदोक्तमन्त्रपुष्पं समर्पयामि।